అడియన్మా శ్రీమతే రామానుజాయ నమః. నమస్కారం. அடியேன் ஸ்ரீமதே ராமானுஜாய நமக. ஹரிய நம. நமஸ்காரம் மேடம். அடியேன் ஸ்ரீமதே ராமானுஜாய நமக. அடியேன்மா ஆமாமா, இன்னைக்கு புனர்பூசம் சுந்தரகாண்டம் ஆரம்பிக்கிறோம். அதனால பால் பாயசம் பண்றேன். நாம இருக்குண்ணா. ஸ்ரீமதி ராமானுஜாய நமக. ஸ்ரீமதே ராமானுஜாய நமக. சூப்பர் மேம். தேங்க்யூ தேங்க்யூ. எல்லாருமே முடிச்சிட்டு கூட ஏதாவது முடிஞ்சத நீங்க பண்ணி நைவேத்தியம் பண்ணலாம். திருக்கம்போ பானகமோ என்ன முடியுமோ இதுதான் பண்ணணுங்கிறது இல்ல. இன்னைக்கு ஆரம்பிக்கிறோங்கிறதுனால சாயங்காலமா கூட விளக்கு இப்ப பண்ண முடியலன்னா கூட நோ இஷ்யூ. சாயங்காலமா கூட ஏதாவது பெருமாளுக்கு பண்ணுங்க, ஒன்னும் பிரச்சனையே இல்ல. இப்ப பண்ண முடிஞ்சவா இப்ப பண்ணிக்கோங்க, அவ்வளவு. பெருமாளுக்கு எப்ப பண்ணாலும் ஓகே. நமஸ்காரம் மாமி. நமஸ்காரம் மாமி. இங்க இருந்தே சேவிச்சுக்கிறேன். ஆசீர்வாதம் பண்ணுங்க. கண்டிப்பா என் ஆசீர்வாதம் என்னைக்கும் உண்டு உனக்கு. தேங்க்யூ மாமி. தேங்க்யூ. எல்லாருக்கும் என்னோட ஆசீர்வாதம்ப்பா. எல்லாரும் நன்னா செய்யுங்க. அவ்வளவுதான். தேங்க்யூ மேம். ஆரம்பிச்சுக்கிறேன் சார். श्रीमान वेंकटनाथार्य कवितार्किक केसरी वेदांताचार्य वर्यो मे सन्निधत्तां सदा हृदि ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवम् उपास्महे विशुद्धविज्ञानघनस्वरूपं विज्ञानविश्राननबद्धदीक्षं दयानिधिं देहभृतां शरण्यं देवं हयग्रीवम् अहं प्रपद्ये. सुंदरे सुंदरो रामः सुंदरे सुंदरी कथा सुंदरे सुंदरी सीता सुंदरे सुंदरं वनं सुंदरे सुंदरं काव्यं सुंदरे सुंदरो कपिः सुंदरे सुंदरं मन्त्रं सुंदरे किं न सुंदरं पूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविता शाखां वन्दे वाल्मीकिकोकिलं वाल्मीकिर्मुनिसिंहस्य कविता वनचारिणः शृण्वन् रामकथानादं को न याति परां गतिं यः पिबन् सततं रामचरितामृतसागरम् अतृप्तस्तं मुनिं वन्दे प्राचेत समकल्मषम् गोष्पदीकृतवाराशिम् अशकीकृतराक्षसम् रामायण महामालारत्नं वन्दे अनिलात्मजम् अञ्जनानन्दनं वीरं जानकी शोकनाशनं
कपीशमक्षहन्तारं वन्दे लङ्का भयङ्करं मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूतमुख्यं श्रीरामदूतं शिरसा नमामि उल्लङ्घ्य सिन्धो सलिलं सलीलं यशोकवह्निं जनकात्मजायाः आदाय तेनैव ददाह लङ्कां नमामि तं प्राञ्जलिराञ्जनेयम् आञ्जनेयमतिपाटलाननं काञ्चनाद्रिकमनीय विग्रहं पारिजाततरुमूलवासिनं भावयामि पवमाननन्दनं यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं बाष्पवारि परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकं वेदवेद्ये परे पुंसि जाते दशरथात्मजे वेदः प्राचेत सादासीत साक्षात् रामायणात्मना तदुपगत समास संधियोगं सममधुरोपणतार्थवाक्यबद्धं रघुवर चरितं मुनि प्रणीतं दशशिरसश्च वदं निशामयध्वं श्रीराघवं दशरथात्मजमप्रमेयं सीतापतिं रघुकुलान्वयरत्नदीपम् आजानुबाहुम् अरविन्ददलायताक्षं रामं निशाचर विनाशकरं नमामि वैदेही सहितं सुरद्रुमतले हैमे महामण्डपे मध्ये पुष्पकमासने मणिमये वीरासने सुस्थितम् अग्रे वाचयति प्रभञ्जनसुते तत्त्वं मुनिभ्यः परं व्याख्यान्तं भरदादितिः परिवृतं रामं भजे श्यामळम् हरे राम हरे राम हरे राम अथ षोडश सर्गः ततो नारायणो विष्णुः नियुक्तः सुरसत्तमैः जानन्नपि सुरानेवं श्लक्ष्णं वचनमब्रवीत् ततो नारायणो विष्णुः नियुक्तः सुरसत्तमैः जानन्नपि सुरानेवं श्लक्ष्णं वचनमब्रवीत् उपायः को वदेतस्य राक्षसादिः पते सुराः यमहं तं समास्थाय निहन्यां ऋषिकण्टकम् एवमुक्तासुराः सर्वे प्रत्युचुर्विष्णुमव्ययम् मानुषं रूपमास्थाय रावणं जहि संयुगे सहिते ते तपस्तीव्रं दीर्घकालमरिन्दमः येन तुष्टो भवद्ब्रह्मा लोककृत् लोकपूर्वजः सन्तुष्टः प्रददौ तस्मै राक्षसाय वरं प्रभुः नानाविधेभ्यो भूतेभ्यः भयं नान्यत्र मानुषात् अवज्ञाताः पुरा तेन वरदाने हि मानवाः एवं पितामहात् तस्मात् परं प्राप्य स गर्वितः उत्सादयति लोकान् स्त्रीन् श्रियश्चाप्यपकर्षति तस्मात् तस्य वधो दृष्टः मानुषेभ्यः परन्तप इत्येतद्वचनं श्रुत्वा सुराणां विष्णुरात्मवान् पितरं रोचयामास तदा दशरथं नृपम् स चाप्यपुत्रो नृपतिः तस्मिन् काले महाद्युतिः अयजत् पुत्र्यामिष्टिं पुत्रेप्सुररिसूदनः स कृत्वा निश्चयं विष्णुः आमन्त्र्य च पितामहम् अन्तर्धानं गतो देवैः पूज्यमानो महर्षिभिः ततो वै यजमानस्य पावकाततुलप्रभं प्रातुर्भूतं महद्भूतं महावीर्यं महाबलं कृष्णं रक्ताम्बरधरं रक्तास्यं दुन्दुभिस्वनं स्निग्धहर्यक्षतनुज श्मश्रुप्रवरमूर्धजं शुभलक्षणसम्पन्नं दिव्याभरणभूषितं शैलशृङ्गसमुत्सेदं दृप्तशार्दूलविक्रमं दिवाकरसमाकारं दीप्तानलशिकोपमं तप्तजाम्बूनदमयीं राजतान्तपरिच्छदां दिव्यपायससम्पूर्णां पात्रीं पत्नीमिव प्रियां प्रगृह्य विपुलां दोर्भ्यां स्वयं मायामयीमिव संवेक्ष्य ब्रवीत् वाक्यम् इदं दशरथं नृपम् प्राजापत्यं नरं विद्धि मामिहाभ्यागतं नृप ततः परं ददा राजा प्रत्युवाच कृताञ्जलिः भगवन् स्वागतं तेस्तु किमहं करवाणि ते अतो पुनरिदं वाक्यं प्राजापत्यो नरो ब्रवीत् राजन् अर्चयता देवान् अद्य प्राप्तमिदं त्वया इदं तु नृपशार्दूल पायसं देवनिर्मितं प्रजाकरं गृहाणत्वं धन्यम् आरोग्यवर्धनं धार्याणामनुरूपाणाम् अश्नीतेति प्रयच्छ वै तासु त्वं प्राप्स्यसे पुत्रान् यदर्थं यजसे नृप तथेति नृपतिः प्रीतः शिरसा प्रतिगृह्यताम् पात्रीं देवान् असम्पूर्णां देवदत्तां हिरण्मयीम् अभिवाद्य च तद्भूतम् अद्भुतं प्रियदर्शनं मुदा परमया युक्तः चकाराभिप्रदक्षिणं ततो दशरथः प्राप्य
पायसं देवनिर्मितं बभूव परमप्रीतः प्राप्य वित्तमिवाधनः ततस्तदद्भुतप्रज्ञं भूतं परमभास्वरं संवर्तयित्वा तत्कर्म तत्रैवान्तरदीयत हर्षरश्मिभिरुद्योतं तस्यान्तःपुरमाभवौ सोऽन्तःपुरं प्रविश्यैव कौसल्यामिदमब्रवीत् पायसं प्रतिगृह्णीष्व पुत्रीयमिदमात्मनः कौसल्यायै नरपतिः पायसार्धं ददौ तदा अर्धादर्थं ददौ चापि सुमित्रायै नराधिपः कैकेय्यै चावशिष्टार्धं ददौ पुत्रार्थकारणात् प्रददौ चावशिष्टार्धं पायसस्यामृतोपमम् अनुचिन्त्य सुमित्रायै पुनरेव महीपतिः एवं तासां ददौ राजा भार्याणां पायसं पृथक् तास्त्वेतत् पायसं प्राप्य नरेन्द्रस्योत्तमा स्त्रियः सम्मानं मेनिरे सर्वाः प्रहर्षोदितचेतसः ततस्तुताः प्राश्य तत् उत्तमस्त्रियः महीपतेरुत्तमपायसं पृथक् हुताशनादित्य समानतेजसः अचिरेण गर्भान् प्रतिपेदिरे तदा ततस्तु राजा प्रसमीक्ष्यता श्रियः प्ररूढगर्भाः प्रतिलभ्यमानसः बभूव हृष्टस्त्रिदिवे यथा हरिः सुरेन्द्रसिद्धर्षिगणाभिपूजितः ततस्तु राजा प्रसमीक्ष्यता स्त्रियः प्ररूढगर्भाः प्रतिलभ्यमानसः बभूव हृष्टस्त्रिदिवे यथा हरिः सुरेन्द्रसिद्धर्षिगणाभिपूजितः इत्याशे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे इति 16 सर्गः। அடுத்தது ராமாவதாரம். अथ 18 सर्गः श्रीरामाद्यवतारः निर्वृत्ते तु क्रतौ तस्मिन् हयमेधे महात्मनः प्रतिगृह्य सुराबालान् प्रतिजग्मुर्यथागतम् निर्वृत्ते तु क्रतौ तस्मिन् हयमेधे महात्मनः प्रतिगृह्य सुराबालान् प्रतिजग्मुर्यथागतम् समाप्तदीक्षा नियमः पत्नीगणसमन्वितः प्रविवेश पुरीं राजा सभृत्य बलवाहनः यथार्हं पूजितास्तेन राज्ञा वै पृथ्वीश्वराः मुदिताः प्रययोर्देशान् प्रणम्य मुनिपुङ्गवम् श्रीमतां गच्छतां तेषां स्वपुराणि पुराततः बलानि राज्ञां शुभ्राणि प्रहृष्टानि चकाशिरे गतेषु पृथ्वीशेषु राजा दशरथस्तदा प्रविवेश पुरीं श्रीमान् पुरस्कृत्य द्विजोत्तमान् शान्तया प्रययौ सार्धम् ऋष्यशृङ्गः सुपूजितः अन्वीयमानो राज्ञाथ सानुयात्रेण धीमता एवं विसृज्य तान् सर्वान् राजा सम्पूर्णमानसः उवास सुखितस्तत्र पुत्रोत्पत्तिं विचिन्तयन् ततो यज्ञे समाप्ते तु ऋतूनां षट्समत्ययुः ततश्च 12 मासे चैत्रे नवमिके स्थितौ नक्षत्रे अदितिदैवद्ये स्वच्छ संस्थेषु 5 ग्रहेषु कर्कटे लग्ने वाक्पता बिन्दुना सह प्रोध्यमाने जगन्नाथं सर्वलोक नमस्कृतं कौसल्या जनयद्रामं सर्वलक्षण संयुतं प्रोध्यमाने जगन्नाथं सर्वलोक नमस्कृतं कौसल्या जनयद्रामं सर्वलक्षण संयुतं विष्णोरर्धं महाभागं पुत्रमैक्ष्वाकवर्धनं कौसल्या शुशुभे तेन पुत्रेणामित तेजसा विष्णोरर्धं महाभागं पुत्रमैक्ष्वाकवर्धनं कौसल्या शुशुभे तेन पुत्रेणामित तेजसा यथावरेण देवानाम् अदितिर्वज्रपाणिना हरतो नाम कैकेय्यां यज्ञे सत्यपराक्रमः साक्षात् विष्णोश्चतुर्भागः सर्वैः समुदितो गुणैः अत लक्ष्मण शत्रुघ्नौ सुमित्रा जनयत्सुतौ सर्वास्त्रकुशलौ वीरौ विष्णोरर्ध समन्वितौ पुष्ये जातस्तु भरतः मीनलग्ने प्रसन्नधीः सात्वे जातौ तु सौमित्री कुलिरेभ्युदिते रवौ राज्ञः पुत्रा महात्मानः 4 जज्ञिरे पृथक् गुणवन्तो अनुरूपाश्च रुच्या प्रोष्ठपदोपमाः जगुः कलं च गन्धर्वाः नन्दृतुश्चाप्सरो गणाः देवदुन्दुभयो नेदुः पुष्पवृष्टिश्च काच्युता
उत्सवश्च महानासीत् अयोध्यायां जनाकुलः तस्याश्च जनसंवादाः नटनर्तकसङ्कुलाः गायनैश्च विराविण्यः वादनैश्च तथा परैः विरेजुर्विपुलास्तत्र सर्वरत्नसमन्विताः प्रदेयांश ददौ राजा सूतमागधवन्दिनां ब्राह्मणेभ्यो ददौ वित्तं गोधनानि सहस्रशः अदित्यैकादशाहं तु नामकर्म तथा करोत् ज्येष्ठं रामं महात्मानं भरतं कैकेयी सुतं सौमित्रिं लक्ष्मणमिति शत्रुघ्नम् अपरं तथा वसिष्ठः परमप्रीतः नामानि कृतवांस्तदा ब्राह्मणान् भोजयामास पौराञ्जानपदानपि अदातात् ब्राह्मणानां च रत्नौघम् अमितं बहु तेषां जन्मक्रियादीनि सर्वकर्माण्यकारयत् तेषां केतुरिव ज्येष्ठः रामो रतिकरः पितुः बभूव भूयो भूतानां स्वयंभूरिव सम्मतः सर्वे वेदविदः शूराः सर्वे लोकहिते रक्ताः सर्वे ज्ञानोपसम्पन्नाः सर्वे समुदिता गुणैः तेषामपि महातेजाः रामः सत्यपराक्रमः इष्टः सर्वस्य लोकस्य शशाङ्क इव निर्मलः गजस्कन्देष्वपृष्ठे च रतश्चर्यासु सम्मतः धनुर्वेदे च निरतः पितृशुश्रूषणे रतः बाल्यात् प्रभृतिषु स्निग्धः लक्ष्मणो लक्ष्मीवर्धनः रामस्य लोकरामस्य भ्रातुर्ज्येष्ठस्य नित्यशः सर्वप्रियकरस्तस्य रामस्यापि शरीरतः लक्ष्मणो लक्ष्मीसम्पन्नः बहिः प्राणैवापरः अचतेन विना निद्रां लभते पुरुषोत्तमः पृष्टम् अन्नम् उपानीतम् अश्नाति न हितं विना यदा हि हयमारूढः मृगयां याति राघवः तदैनं पृष्ठतो भेति सदनुः परिपालयन् भरतस्यापि शत्रुघ्नः लक्ष्मणो वरजो हि सः प्राणैः प्रियतरो नित्यं तस्य चासीत् तथा प्रियः स चतुर्भिर्महाभागैः पुत्रैर्दशरथः प्रियैः बभूव परमप्रीतः देवैरिव पितामहः ते यदा ज्ञानसम्पन्नाः सर्वे समुदिता गुणैः श्रीमन्तः कीर्तिमन्तश्च सर्वज्ञा दीर्घदर्शिनः तेषामेवं प्रभावाणां सर्वेषां दीप्ततेजसां पिता दशरथो हृष्टः ब्रह्मालोकादिपो यथा ते चापि मनुजव्याघ्रा वैदिकाध्ययने रताः पितृशुश्रूषणरताः धनुर्वेदे च निष्ठिताः अत राजा दशरथः तेषां दारक्रियां प्रति चिन्तयामास धर्मात्मा सोपाध्याय स बान्धवः तस्य चिन्तयमानस्य मन्त्रिमध्ये महात्मनः अभ्यागच्छन् महातेजाः विश्वामित्रो महामुनिः स राज्ञो दर्शनाकाङ्क्षी द्वाराध्यक्षानुवाचः शीघ्रमाज्ञातमां प्राप्तं कौशिकं घादिनः सुतं तच्छ्रुत्वा वचनं त्रासात् राज्ञो भीष्मपितुर्द्रुवुः सम्भ्रान्तमनसः सर्वे तेन वाक्येन चोदिताः ते गत्वा राजभवनं विश्वामित्रं ऋषिं तदा प्राप्तमावेदयामासुः कृपायेक्ष्वाकवे तदा तेषां तद्वचनं श्रुत्वा सपुरोधः समाहितः प्रत्युज्जगाम तं हृष्टः ब्रह्माणमिव वासवः स दृष्ट्वा ज्वलितं दीप्त्या तापसं संशितव्रतं प्रहृष्टवदनो राजा ततोऽर्घ्यम् उपहारयत् स राज्ञा प्रतिगृह्यार्घ्यम् शास्त्रदृष्टेन कर्मणा कुशलं चाव्ययं चैव पर्यपृच्छन्नराधिपं पुरे कोशे जनपदे बान्धवेषु सुहृत्सु च कुशलं कौशिको राज्ञः पर्यपृच्छत् सुधार्मिकः अपि ते सन्नताः सर्वे सामन्तारिपवोजिताः दैवं च मानुषं चापि कर्म ते साध्वनुष्ठितं वसिष्ठं च समागम्य कुशलं मुनिपुङ्गवः ऋषींश्चान्यान् यथा न्यायम् महाभागानुवाचः ते सर्वे हृष्टमनसः तस्य राज्ञो निवेशनं विदिशुः पूजितास्तत्र निषेधुश्च यथार्हतः अत हृष्टमना राजा विश्वामित्रं महामुनिं
उवाच परमोदारः दृष्टस्तम् अभिपूजयन् यथामृतस्य सम्प्राप्तिः यथा वर्षमनूदके यथा सदृशदारेषु पुत्रजन्मा प्रजस्य च प्रनष्टस्य यथा लाभः यथा हर्षो महोदयः तथैवागमनं मन्ये स्वागतं ते महामुने कं च ते परमं कामं करोमि किमु हर्षितः पात्रभूतोऽसि मे ब्रह्मन् दिष्ट्या प्राप्तोऽसि धार्मिक अद्य मे सफलं जन्म जीवितं च सुजीवितं पूर्वं राजर्षि शब्देन तपसा द्योतितप्रभः ब्रह्मर्षित्वम् अनुप्राप्तः पूज्योऽसि बहुधा मया तदद्भुतमिदं ब्रह्मन् पवित्रं परमं मम शुभक्षेत्रकदश्चाहं तव सन्दर्शनात् प्रभो ब्रूहि यत्प्रार्थितं तुभ्यं कार्यमागमनं प्रति इच्छाम्यनुगृहीतोऽहं त्वदर्थपरिवृद्धये कार्यस्य न विमर्शं च गन्तुमर्हसि कौशिक कर्ता चाहमशेषेण दैवतं हि भवान् मम चायमनुप्राप्तः महानभ्युदयो द्विज तवागमनजः कृत्स्नः धर्मश्चानुत्तमो मम तवागमनजः कृत्स्नः धर्मश्चानुत्तमो मम इति हृदयसुखं निशम्य वाक्यं श्रुतिसुखमात्मवता विनीतमुक्तं प्रतितगुणयशा गुणैर्विशिष्टः परमऋषिः परमं जगामहर्षम् इति हृदयसुखं निशम्य वाक्यं श्रुतिसुखमात्मवता विनीतमुक्तं प्रतितगुणयशा गुणैर्विशिष्टः परमऋषिः परमं जगामहर्षम् इत्याशे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे इति 18 सर्गः அடுத்தது சீதா கல்யாணம் 73வது சர்க்கம் अथ 3सप्ततितमः सर्गः दशरथपुत्रोद्वाहः यस्मिंस्तु दिवसे राजा चक्रे गोदानमुत्तमं तस्मिंस्तु दिवसे शूरः युधाजित् समुपेयिवान् यस्मिंस्तु दिवसे राजा चक्रे गोदानमुत्तमं तस्मिंस्तु दिवसे शूरः युधाजित् समुपेयिवान् पुत्रः केकेयराजस्य साक्षात् भरतमातुलः दृष्ट्वा पृष्ट्वा च कुशलं राजानमिदमब्रवीत् केकेयाधिपति राजा स्नेहात् कुशलमब्रवीत् येषां कुशलकामोऽसि तेषां सम्प्रत्यनामयम् स्वश्रियं मम राजेन्द्र द्रष्टुकामो महीपतिः तदर्थम् उपयातोऽहम् अयोध्यां रघुनन्दन श्रुत्वा त्वहमयोध्यायां विवाहार्थं तवात्मजान् मिथिलाम् उपयातांस्तु त्वया सह महीपते त्वरयाभि उपयातोऽहं द्रष्टुकामस्वसुसुतम् अथ राजा दशरथः प्रियातिथिमुपस्थितं दृष्ट्वा परमसत्कारैः पूजनार्हमपूजयत् ततस्तामुषितो रात्रिं सह पुत्रैर्महात्मभिः प्रभाते पुनरुत्थाय कृत्वा कर्माणि कर्मवित् ऋषींस्तदा पुरस्कृत्य यज्ञवाटमुपागमत् युक्ते मुहूर्ते विजये सर्वाभरणभूषितैः भ्रातृभिः सहितो रामः कृतकौतुकमङ्गलः वसिष्ठं पुरतः कृत्वा महर्षीनपरानपि पितुः समीपमाश्रित्य तस्थौ भ्रातृभिरावृतः वसिष्ठो भगवानेत्य वैदेहमिदमब्रवीत् राजा दशरथो राजन् कृतकौतुकमङ्गलैः पुत्रैर्नरवरश्रेष्ठ दातारमभिकाङ्क्षते दातृप्रतिगृहीतृभ्यां सर्वार्थाः प्रभवन्तिः स्वधर्मं प्रतिबध्यस्व कृत्वा वैवाह्यमुत्तमम् इत्युक्तः परमोदारः वसिष्ठेन महात्मना प्रत्युवाच महातेजाः वाक्यं परमधर्मवित् कस्तितः प्रतिहारो मे तस्याज्ञा सम्प्रतीक्ष्यते स्वगृहे को विचारोऽस्ति यथा राज्यमिदं तव कृतकौतुक सर्वस्वा वेदिमूलम् उपागताः मम कन्या मुनिश्रेष्ठ दीप्तावन्नेरथार्चिषः सज्जोऽहं त्वत्प्रतीक्षोऽस्मि वेद्यामस्यां प्रतिष्ठितः अविघ्नं क्रियतां सर्वं किमर्थं हि विलम्ब्यते तद्वाक्यं जनकेनोक्तं श्रुत्वा दशरथस्तदा प्रवेशयामास सुतान् सर्वान् ऋषिगणानपि ततो राजा विदेहानां वसिष्ठमिदमब्रवीत्
कारयस्व ऋषे सर्वं ऋषिभिः सह धार्मिकं रामस्य लोकरामस्य क्रियां वैवाहिकीं प्रभो तथेत्युक्त्वा तु जनकं वसिष्ठो भगवान् ऋषिः विश्वामित्रं पुरस्कृत्य शतानन्दं च धार्मिकं प्रपामथे तु विधिवत् वेदिं कृत्वा महातपाः अलञ्चकारतां वेदिं गन्धपुष्पैः स्तमन्ततः सुवर्णपालिकाभिश्च चित्रकुम्भैश्च साङ्कुरैः अङ्कुराढ्यैः शरावैश्च धूपपात्रैः सधूपकैः शङ्खपात्रैः सुवैः सुग्भिः पात्रैरर्घ्याभिपूरितैः राजपूर्णैश्च पात्रीभिः अक्षतैरपि संस्कृतैः दर्भैः समैः समास्तीर्य विधिवन्मन्त्रपूर्वकम् अग्निमाधाय वेद्यां तु विधिमन्त्रपुरस्कृतम् जुहावाग्नौ महातेजाः वसिष्ठो भगवान् ऋषिः ततः सीतां समानीय सर्वाभरणभूषितां समक्षमग्ने संस्थाप्य राघवाभिमुखे तदा अब्रवीजनको राजा कौसल्यानन्दवर्धनम् इयं सीता मम सुता सह धर्मचरी तव प्रतीच्य चैनां भद्रं ते पाणिं गृह्णीष्व पाणिना इयं सीता मम सुता सह धर्मचरी तव प्रतीच्य चैनां भद्रं ते पाणिं गृह्णीष्व पाणिना पतिव्रता महाभागा चायेवानुगता सदा इत्युक्त्वा प्राक्षिपद्रा मन्त्रपूतं जलं तदा पतिव्रता महाभागा चायेवानुगता सदा इत्युक्त्वा प्राक्षिपद्रा मन्त्रपूतं जलं तदा साधु साध्विति देवानां ऋषीणां वदतां तदा देवदुन्दुभि निर्घोषः पुष्पवर्षो महानभूत् एवं दत्त्वा सुतां सीतां मन्त्रोदक पुरस्कृताम् अब्रवीत् जनको राजा हर्षेणाभिपरिप्लुतः लक्ष्मणा गच्छ भद्रं ते ऊर्मिळामुद्यतां मया प्रतीच्य पाणिं गृह्णीष्व मा भूत्कालस्य पर्ययः तमेव मुक्त्वा जनकः भरतं चाभ्यभाषत पाणिं गृहाण माण्डव्याः पाणिना रघुनन्दन शत्रुघ्नं चापि धर्मात्मा अब्रवीत् जनकेश्वरः श्रुतकीर्त्या महाबाहो पाणिं गृह्णीष्व पाणिना सर्वे भवन्तः सौम्याश्च सर्वे सुचरितव्रताः पत्नीभिः सन्तु काकुत्स्था मा भूत्कालस्य पर्ययः जनकस्य वचनं श्रुत्वा पाणिन् पाणिभिरस्पृशन् चत्वारस्ते चतस्रुणां वसिष्ठस्य मते स्थिताः अग्निं प्रदक्षिणं कृत्वा वेदिं राजानमेव च ऋषींश्चैव महात्मानः सभार्या रघुसत्तमाः यथोक्तेन तदा चक्रुः विवाहं विधिपूर्वकं काकुत्स्थैश्च गृहीतेषु ललितेषु च पाणिषु पुष्पवृष्टिर्महत्यासीत् अन्तरिक्षात् सुभास्वरा दिव्यदुन्दुभि निर्कोशैः गीतवादित्रनिस्वनैः तन्ऋतुश्चाप्सरसङ्घाः गन्धर्वाश्च जगुः कलम् विवाहे रघुमुख्यानां तदद्भुतमदृश्यत ईदृशे वर्तमाने तु दुर्योद्गुष्टनिनादिते त्रिरग्निं ते परिक्रम्य ओहुर्भार्या महौजसः अथोपकार्यां जग्मुस्ते सभार्या रघुनन्दनाः राजाप्यनुययौ पश्यन् सर्षिसङ्घस्य बान्धवः अथोपकार्यां जग्मुस्ते सभार्या रघुनन्दनाः राजाप्यनुययौ पश्यन् सर्षिसङ्घस्य बान्धवः इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे इति 370तमः सर्गः सुन्दरकाण्डस्य फस्ट् श्लोकं सेविचितु मङ्गलं सेवितु ततो रावणनीतायाः सीताया शत्रुकर्षणः येष पदमन्वेष्टुं चारणाचरिते पति ततो रावणनीतायाः सीताया शत्रुकर्षणः येष पदमन्वेष्टुं चारणाचरिते पति नाळिलन्न सुन्दरकाण्ड पारायण मङ्गलं सेविक एवमेतत् पुरावृत्तमाख्यानं भद्रमस्तु वः प्रव्याहरत विश्रब्धं बलं विष्णोः प्रवर्धतां लाभस्तेषां जयस्तेषां कुतस्तेषां पराभवः येषामिन्दीवरश्यामः हृदये सुप्रतिष्ठितः काले वर्षतु पर्जन्यः पृथ्वी सस्यशालिनी देशोऽयं क्षोभरहितः ब्राह्मणा सन्तु निर्भयाः कावेरि वर्धतां काले काले वर्षतु वासवः श्रीरङ्गनाथो जयतु श्रीरङ्गश्रीश्च वर्धतां स्वस्ति प्रजाभ्यः परिपालयन्तां न्यायेन मार्गेण महीमहीषाः गो ब्राह्मणेभ्यः शुभमस्तु नित्यं
लोका समस्ता सुखिनो भवन्तु मंगलम कौसलेन्द्राय महनीय गुणाभये चक्रवर्ती तनुजाय सार्वभौमाय मंगलम वेद वेदांत वेद्याय मेघश्यामल मूर्तये पुंसां मोहन रूपाय पुण्यश्लोकाय मंगलम विश्वामित्रान्तरंगाय मिथिला नगरीपतेः भाग्यानां परिपाकाय भव्यरूपाय मंगलम पितृभक्ताय सततं भ्रातृभिः सह सीतया नन्दिता लोकाय रामभद्राय मंगलम त्यक्तसाकेतवासाय चित्रकूटविहारिणे सेव्याय सर्वयमिनां धीरोदाराय मंगलम सौमित्रिणा च जानक्या चापबाणासिधारिणे संसेव्याय सदा भक्त्या स्वामिने मम मंगलम दंडकारण्यवासाय कंडितामरशद्रवे रुद्रराजाय भक्ताय मुक्तिदायास्तु मंगलम सादरं शबरी दत्त फलमूलाभिलाषिने सौलभ्य परिपूर्णाय सत्वोद्रिक्ताय मंगलम अनुमत्समवेताय हरीशाभीष्टदायिने वालि प्रमतनायास्तु महाधीराय मंगलम श्रीमते रघुवीराय सेतुल्लंघित सिंधवे जितराक्षसराजाय रणधीराय मंगलम आसाद्य नगरीं दिव्यामभिषिक्ताय सीतया राजाधिराज राजाय रामभद्राय मंगलम मंगलाशासनपरैः पदाचार्य पुरोगमैः सर्वैश्च पूर्वैः आचार्यैः सत्कृतायास्तु मंगलम कवितार्किक सिंहाय कल्याण गुणशालिने श्रीमते वेंकटेशाय वेदांत गुरवे नमः श्रीमते निगमांत महादेशिकाय नमः श्रीमते रामानुजाय नमः श्री गुरुभ्यो नमः धन्यवाद सूपर मैम एक्सलेंट థ్యాంక్ యూ మ్యామ్. थैंक यू मैम नमस्कार Thank you. थैंक यू मैम ओके मैम థ్యాంక్ యూ రమా. थैंक यू मैम